श्रीमान् सतीदेव्यास्तु गर्भजः याचकानां कल्पतरोरधिकक्ष हुताशनात् शृङ्गवीरपुराधीशात् रामतो लब्ध जीविकः नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमोमार्धदेहं लघुशब्देन्दु शेखरम्। इदानीम् अस्माकं लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य संबोधने च इति सूत्रं लघुशब्देन्दुशेखरदिशा प्रायः भागद्वयेन अस्माभिः व्याख्यातम्। इदानीं संबोधने च इति सूत्रस्य तृतीयो भागः अयम्। तत्र विविध मतमतान्तराणां किंचित अस्माकं किं भवति चिन्तनं करणीयं भवति। तावत् प्रथमतया अस्माकं नैयायिकानां मते विभक्त्यर्थ निर्णय नामके ग्रंथे आचार्य गिरधर उपाध्याय विरचिते ग्रंथे संबोधने च इति सूत्रस्य व्याख्यानं तत्र अनेक प्रकारेण कृतं वर्तते। अस्माकं टीकादिषु ग्रंथेषु तस्य उल्लेखः प्राप्यते। तत्र गिरधर महाभागाः आचार्याः एवं वदन्ति संबोधने चेति संबोधनं बोधोद्देशिका इच्छा इति संबोधन शब्दस्य अर्थः बोधोद्देशिका इच्छा इत्यकृतः। तत्र ज्ञानम् इच्छा च खण्डशः प्रथमार्थः। यथा एक वृन्तगत फलद्वयन्यायेन तत्र अस्माकं एकस्याम या प्रथमायामेव तत्र ज्ञाननिरूपिता एवं च इच्छानिरूपिता खण्डसा शक्ति वर्तते। तथा च शक्यार्थः संबोधने च सूत्रेण या नियमेन नियमिता प्रथमा तस्याः प्रथमायाः अर्थः ते वदन्ति ज्ञानम् इच्छा च खण्डशः प्रथमार्थः। तथा च तत्र समन्वयमपि प्रदर्शयन्ति। तत्र प्रातिपदिकार्थः यस्माकं यथा राम मां पाहि इत्यत्र राम यः प्रातिपदिकार्थः सः स्वर्थः यस्माकं संबोधने आगता यस्माकं प्रथमा विभक्ति तदर्थः वर्तते बोधोद्देशिका इच्छा। तत्र ज्ञानम् इच्छा च खण्डसा शक्ति। तदानीं ते वदन्ति तत्र ज्ञाने प्रकृत्यर्थः समवेतत्वसंबंधेन ज्ञाने अन्वेति।
तथा च प्रातिपदिकार्थान्विते ज्ञाने तत्रैव उद्देश्यता संबंधेन तस्मिन् ज्ञाने इच्छा अन्वेति एवंच ज्ञानंच विशिष्ट विषयता संबंधेन तत्र वाक्यार्थे अन्वेति एवं तैः प्रतिपाद्यते आचार्यैः। एवंच प्रातिपदिकार्थसमवेत ज्ञानस्य उद्देश्यतया ज्ञानसमवायितया उद्देश्यत्वरूपं संबोध्यत्वम् अर्थतः प्रातिपदिकार्थस्य प्रतीयते इति ते वदन्ति। तथा च एतदेव संबोध्यत्वं काशिकायाम् अभिमुखीपदेन उक्तम् इति अस्माकम् आचार्याणां गिरिधर महोदयानाम् अयं खलु ग्रन्थः वर्तते। तत्र महान् विचारः कृतः वर्तते। तथापि केवलं तत्रत्या यः प्रथमः भावः वर्तते आचार्यस्य, सः भावः अत्र मया उपस्थापितः। एवंच अस्माकम् आचार्याः वदन्ति, टिप्पणकारः ते कथयन्ति संबोधने चेति लघुशब्देन्द्रशेखरस्य दीपकनामकः यः अस्माकं टीकः ग्रन्थः, तत्र ते वदन्ति अत्र केचन नैयायिकाः समीहितं बोधनं संबोधनम् इति व्युत्पत्तिम् अनुसृत्य विषयत्वस्य आकांक्षा लभ्यत्वात् समीहा संबोधनञ्च खण्डशः विभक्ति शक्यम् इति। अत्रापि खण्डशः शक्तिः समीहा इच्छा बोधनं ज्ञानम् इति संबोधनपदे एव समपदेन समीहा बोधनपदेन ज्ञानम् इति संबोधनयः शब्दः वर्तते। अस्माकं संबोधने चेत् सूत्रं वर्तते, तत्र यत् संबोधने लिखितं वर्तते तत्रैव संबोधने तत्र संबोधन तर्हि समर्थः तैः कृतः इच्छा बोधनं नाम ज्ञानम्। एवंच तस्मिन् ज्ञाने यस्मात् अयम् अस्माकं प्रथमा प्रत्ययः आयाति, तस्य प्रत्ययस्य या खलु प्रकृतिः सः प्रकृत्यर्थः तस्मिन् ज्ञाने समन्वेति इति ते वदन्ति नैयायिकानां मते। तथा च राम मां पाहि इति कथयन्ति। अत्र एतस्य नैयायिक अभिप्रेत संबोधन पदार्थस्य इत्थं समन्वयं प्रदर्शयन्ति अस्माकम् आचार्याः। तत्रापि यथा गिरिधरमहाभागेन प्रकृत्यर्थस्य संबोधन पदार्थस्य बोधने तत्र अस्माकं समवेतत्वसम्बन्धेन प्रकृत्यर्थस्य अन्वयः कृतः। तद्वत् अत्रापि अस्माकं विभक्त्यर्थ यद्वर्तते ज्ञानं तस्मिन् यतोहि ज्ञानं कुत्रचित् आत्मनि समवायेन तिष्ठते, एवंच ज्ञानं समवेतं भवति। तथा च प्रकृत्यर्थः रामः इतरां मां इति प्रकृत्युदाहरणे राम इति अस्माकं प्रकृत्यर्थः, स च प्रकृत्यर्थः
स्वसमवेति ज्ञाने समवेतत्वसम्बन्धेन अन्वेति। एवञ्च तदतिच्छायाः तत्रैव ज्ञानविषयिणी या इच्छा इति कृत्वा कद इच्छाया विषयता संबंधेन तत्रैव अन्वयः। अत्र इच्छापदेन कः अर्थः संबोधन तत्र समपदेन समीहा विवक्षिता। समीहानाम् इच्छा कस्य इच्छा इति मनसि भवति किं संबोध्यस्य संबोधनकर्तुः वा इच्छा। उपस्थितिं परित्यज्य अनुपस्थितिकल्पनायाः अन्यायत्वात् इति सिद्धान्तात् ते वदन्ति अस्माकं प्रयोक्तुरेव अत्र प्रत्यासन्नत्वात्। या अस्माकं प्रयुक्ता संबोधयिता वर्तते तस्य एव अस्माकम् अत्र समीहा ग्राह्या। तथा च अस्माकं किं करणीयं भवति इदानीं तदानीं तार्किकाः वदन्ति तादृशस्य पुनः प्रवर्तनाविषयक यतो राम मां पाहि इत्यस्य ते एवं विवरणं कुर्वन्ति वाक्यार्थम् उपस्थापयन्ति। ते कथयन्ति प्रयोक्तृच्छा विषय राम समवेत ज्ञान विषय मत कर्मक पाहि पदेन प्रवर्तनागत प्रवर्तना विषय रक्षण जनक कृतिमांस्त्वं राम मां पाहि इत्यादि तार्किक मतानुसारेण अस्य वाक्यस्य बोधा भवति। तत्रैव अस्माकम् आचार्याः वदन्ति तत्र गदाधरभट्टाचार्यस्य मतस्यापि तत्र किञ्चिदस्माभिः इदानीम् उल्लेखः क्रियते। तै उच्यते संबोधनं समीहा इति व्युत्पत्तिम् अवलम्ब्य तथा च अत्र श्रोतृसमवेतबोध इच्छायाः लाभात् ते वदन्ति संबोधनपदाव्यवहितवाक्यजनबोधाश्रितप्रकारक इच्छायां विभक्त्यर्थम् अंगीकृत्य पुनः तस्याः एव प्रकृत्यर्थरामादौ विषयतासम्बन्धेन अन्वयम् अंगीकुर्वन्ति इति ते अस्माकम् आचार्याः। तथा च निरूपणं कुर्वन्ति नामार्थस्य स्वाप्रकृत्यर्थ प्रत्यार्थ अन्वयद्वारैव पुत्रक्रियायाम् अन्वयः। नाम प्रकृति प्रत्ययु सार्थं ब्रूता प्रत्यार्थस्य प्राधान्य इत्यादि सिद्धांता रीत्या पूर्वं नामार्थस्य पुत्रन्वयः प्रत्यार्थी अन्वयः प्रत्यार्थद्वारा तस्य क्रियायाम् अन्वय इति नियमानुरोधेन ते एकं नियमं प्रतिपादयन्ति ते आचार्या नामार्थस्य स्वप्रकृतिक प्रत्यार्थ अन्वद्वारैव क्रियान्वयः इति कथन्ति। यतो भेदसम्बन्धेन साक्षात् अन्वयस्य अभ्युत्पन्नत्वात् इति वर्तते व्युत्पत्तिवादग्रन्थे। एवञ्च सर्वत्रापि तैः तेषां मतानुसारेण वाक्यार्थमतकर्मरक्षणादेः संबोधन विभक्त्यर्थ एकदेशे बोधे विषयित्वसम्बन्धेन अन्वयः। तथा च इदानीं यत्र राम मां पाहि इत्यादि स्थलेषु ते वदन्ति मतकर्मरक्षण विषयकबोधाश्रितप्रकारक इच्छा विषयत्वरूपं संबोध्यत्वं शब्दता एव लभ्यते इति अस्माकम् आचार्याः वदन्ति। गदाधरभट्टाचार्यस्य अयं पक्षः। तत्र अस्माकं मीमांसका भाट्टचिन्तामणिग्रन्थानुसारेण श्रीगाघाभट्टेति तत्र तर्कपादे
प्रातिपदिकार्थ निरूपण प्रसंगे तेन किंचित तत्र निर्देशः कृतः वर्तते। स वदति एवञ्च संबोधने च इत्यत्रापि किं वर्तते, संबोध्यते प्रथमायाः न शक्तिः, संबोध्यते प्रथमायाः न शक्ति उच्यते, अपितु हे देवदत्त पच इत्यत्रापि संबोध्यस्य विभक्तरथस्य धात्वर्थी कर्तृत्वेन अन्वयापत्ति ते वदन्ति। संबोध्यस्य विभक्त्यर्थस्य अतः ते कथयन्ति केवलम् आमन्त्रितसंज्ञान्तर प्रयुक्त कार प्राप्त्यर्थम अर्थात उदात्त अनुदात्त आदि कार प्राप्त्यर्थम संबोधने च सूत्रं कर्तव्यं। तैः संबोधने च सूत्रस्य गाघाचार्येण एवं उच्यते गाघा भट्टाचार्येण, तदानीं तैः उच्यते संबोधने या प्रथमा सा आमन्त्रितम् इति वदन्ति। अतो न प्रथमायाः किंचित् वाच्यं किंतु आख्यातार्थ उक्तार्थ अनुवादः ते वदन्ति। प्रथमायाः न कश्चन वाच्यार्थः एवञ्च प्रथमा तत्र आख्यातार्थ या कर्ता वर्तते तस्य कर्तुरेव अनुवादिका भविष्यति अस्माकं प्रथमा, ते अस्माकम् आचार्याः भाट्टचिन्तामणिकाराः गाघा भट्टाचार्य महाभागाः एवं तत्र निरूपयन्ति। अस्माकं शाब्दिक सिद्धान्ते अत्यंत प्रमाणभूताः अस्माकम् आचार्याः भरतहरि महाभागाः संबोधन विषये निरूपयन्ति ते किं तावत् संबोधनं, संबोधन रूपं किमस्ति इति साधन समुद्देशे आचार्येण तत्र मतद्वयेन तत्र संबोधनस्य विवरणं कृतम्। एकस्तावत् वृद्धानां पक्षः, अपरस्तावत् ततः इतरेषां पक्षः इति कृत्वा संबोधने चैतसूत्रस्य द्विधा व्याख्यानम् अस्माकम् आचार्येण भर्तृहरि महोदयेन कृतं वर्तते। तत्र अस्माकं सिद्धस्याभिमुखी भावमात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते इति ते आचार्याः वदन्ति। तथा च हेलराजः तत्र किञ्चित् लिखति किं तावत् संबोधनम् अस्याः कारिकायाः विवरणं तत्र करोति। कथयति परिसमाप्तरूपस्य पदार्थस्य क्रियायां विनियोगार्थं यदभिमुखीकरणं तावन्मात्रं संबोधनं प्रातिपदिकार्थाधिकं रूपं, प्रातिपदिकार्थापेक्षया एतद् अधिकं रूपं वर्तते अभिमुखीकरणं। यतोहि स्वाद्रव्यलिंग संख्याकारक एतत् एतेषु मध्ये अयम् अर्थः न समः विष्टः। अतः मात्रग्रहणेन प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथम इत्यत्र मात्रग्रहणेन कर्मादि साधन रूपतां संबोधनस्य अपावर्तयति। यह एव हि गमनादौ नियुज्यते कर्ता स एव अभिमुखीकृतः संबोधनाधिकः। अभिमुखीकृतस्य नियोगोत्तरकालं क्रियासाधनात् परंपरया क्रिया उपकारकताम् अनुभवति, संबोधनं न साक्षात्कारकम् इति वदति। तदानीम् अस्माकम् अम्बाकर्त्री महोदयाः
अस्याः कारिकायाः एवं विवरणं कुर्वन्ति। सिद्धस्य परनिष्पन्नरूपस्य न तो निष्पद्यमानरूपस्य पदार्थस्य तत्तत् क्रियायां कथयन्ति प्रवर्तनार्थं सिद्धस्य विमुखीमावा। तदानीं कथयति प्रवर्तनार्थम् अभिमुखी भावमात्रम्। कुतः? तदानीं भावशब्दस्य व्युत्पत्तिं करोति। भावयतेर्घञि भावनम् इत्यर्था भावपदम्। सिद्धस्य विमुखी भावा इत्यत्र जा भावपदार्थः। तत्र भावपदेन भावनं ग्राह्यं। भावनं नाम भावपदार्थः। अथवा कथयति भावयतीति भावः तत्र अंतर्भावितनर्थात् भवतेर्घञि इति तैः कथितम्। अर्थात अभिमुखीकरणमात्रं संबोधनम्। तच्च अस्माकं प्रातिपदिकार्थात् प्रवृत्तनिमित्तदाश्रयरूपप्रातिपदिकार्थात् अधिकं वर्तते। यतो हि नागे समते प्रवृत्तिनिमित्तदाश्रयः प्रातिपदिकार्थः ततो अधिकं वर्तते। अत्र अस्माकं अभिमुखी भवनम् अधिकं वर्तते इति कृत्वा तेन प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमे सूत्रेण प्रथमा न प्राप्ता। तदर्थं तत्र अस्माकं संबोधने च इदं सूत्रं करणीयं। ते आचार्याः एवं प्रतिपादयन्ति। चिन्तयन्तु। कथयन्ति तत्र उन्मुखीकरणमात्रम् अतएव विदुः संबोधनं। विदुः संबोधनं नाम अभिमुखीकरणं। विदुर् क्रिया वर्तते। के विदुः? तदा कथयन्ति वैयाकरणाः शाब्दिकाः। तच्च संबोधनं न कारकं यतः प्राप्ताभिमुख्यः अभिमुखीकृता अर्थात्मा नाम प्रातिपदिकार्थः। अतिरिक्तं प्राप्ताभिमुख्यो ह्यर्थात्मा। ह्यर्थ नाम अर्थात्मा। अर्थात्मा एतस्य अर्थः प्रातिपदिकार्थात्मा। प्रातिपदिकार्थ इति ह्यर्थात्मा नाम प्रातिपदिकार्थ कर्तृरूपः संबोधनाधिकः। संबोधन क्रियाकर्मत्व विशिष्ट एव अभिमुखीकृतः। अतः एव उच्यते क्रियासु आनयन दर्शनादि क्रियासु विनियुज्यते नाम प्रवर्त्यते नियोगं द्वारीकृत्य परंपरया क्रियापकारकत्वात् संबोधनम् अपि कारके आगच्छति न कारकेषु परिगणितं। तथापि कुतः न परिगणितं कारक अधिकारे? यतो हि साक्षात् न उपकारयति परंपरया उपकारं करोति इति कृत्वा ते वदन्ति अस्य संबोधने च सूत्रस्य कारक अधिकारे पाठः न वर्तते। अतः अस्मात् कारणात् एव। किंच अस्माकं यः वर्तते गमनादौ या नियुज्यते सा कर्ता अभिमुखीकृतः संबोधनाधिकः प्रातिपदिकार्थात्। तत्र अस्माकं प्रातिपदिकार्थमात्रे प्रथमा या विधीयमाना वर्तते न प्राप्नोति। अतः संबोधने च इदं सूत्रं कर्तव्यम् इति तेषाम् आशयः। तत्र पुनः तत्र मतान्तरस्य उल्लेखः आचार्येण क्रियते। यद्यपि एकः पक्षः उक्तः पुनः तत्रैव ते कथयन्ति संबोधनं न वाक्यार्थ इति वृद्धेभ्यः आगमः इति अस्माकं साधनसमुद्देशस्य अपरा कारिका तत्रैव वर्तते। ते कथयन्ति संबोधनं न वाक्यार्थ इति वृद्धेभ्यः आगमः।
तत्र आगमशब्दार्थः कः तदानीं तत्र अस्माकम् आचार्यः लिखति आगमपदार्थः का वर्तते तदानीं कथयति निश्चायकं प्रमाणम् आगमः। निश्चायकं यत् प्रमाणं भवति तदेव अस्माकम् आगमपदेन अत्र उल्लेखः कृतः। अर्थात् इतर पदनिरपेक्षेण संबोध्यतावगतेः पदार्थेव संबोधनं क्रिया आकांक्षितत्वे क्रियां वाञ्छति तथापि तत्र न कर्मादिकं वाञ्छति इति ते वदन्ति। अतः न वाक्यार्थत्वम् इति संबोधनस्य अपि तु गम्यमानक्रियं चैकं पदं वाक्यं वृक्षा इत्यादिवत् वाक्यार्थो विबोधनं संभवत्येव पश्चात् पूर्वम् एवं निरूपयन्ति। अर्थात् नियमेन क्रिया आपेक्षत्वेपि संबोधनं वाक्यार्थ इति वृद्धिभ्यः निश्चय प्रमाणमूलकः शब्दः श्रूयते। वाक्यार्थः का वर्तते संबोधनं वाक्यार्थ अर्थात वस्तुतस्तु निश्चयात्मक आप्तवाक्यरूपयः प्रमाणागमः नियमेन अस्माकं संबोधन पदार्थ क्रियायाः आकांक्षां करोति इति कृत्वा संबोधनं भवति अस्माकं पदार्थः न तु वाक्यार्थः। यथा अन्यत्र यः अस्माकं संबंधादिरूपः अर्थः समायाति समविभ्यार्बलात् स उच्यते वाक्यार्थः। अयं च पदार्थेव न तु वाक्यार्थः। यतोहि पदान्तरनिरपेक्षतया संबोधनस्य प्रतीतिः भवति इति कृत्वा अतः कर्मादीनां अनपेक्षितक्रियायां साधनत्वं न कल्प्यते इति महान् तत्र अस्माकं टीकाकृतभिः साधनसमुद्देशे महान् तत्र विचारः कृतः वर्तते। एवञ्च अस्माकं तत्र वैयाकरणमतेपि द्वौ पक्षौ भवतः अतएव टीकाकृतभिः तौ पक्षौ निरूपितौ। कथयति नवीनास्तु सिद्धस्य मौखीभावमात्रं संबोधनं विदुः इति प्राप्ताभिमुख्यर्थात्मा क्रियासु विनियुज्यते इति अस्माकम् एकः पक्षः। प्राचीन वृद्धपदेन प्राचीन वैयाकरणानां मतम् एवं सः लिखति दीपकग्रन्थः निरूपयति। प्राचीन वैयाकरणास्तु प्रोक्तवचनार्थावबोधाय अवधानादि वैशिष्ट्योपलक्षित अवस्थितिरूपः स्य अवमुखी भावस्यापि संबोधनपदप्रयोगे प्रतीतेः बोधनाय सम्मुखीकरणं संबोधनमिति व्युत्पत्त्या ते कथयन्ति। प्रकृतवाक्यार्थविषयक बोधफलकसूत्राभिमुखी भावरूप व्यापारानुकूल व्यापारः विभक्त्यर्थः इति वदन्ति। सच प्रयोजकनिष्ठ इच्छारूपः प्रयोजको भविष्यति कः अस्माकं प्रयोजकः अत्र भविष्यति अस्माकं संबोधयिता। य आगच्छति सः प्रयोज्यो भविष्यति संबोध्यः इति कृत्वा ते कथयन्ति। सा इच्छा प्रयोजकनिष्ठरूपः तत्रैव इच्छायां व्यापारः अनुकूलत्व व्यापारानुकूलत्वञ्च केन व्यापारविषयकत्वमेव व्यापारानुकूलत्वं व्यापारविषयिणी इच्छा व्यापारानुकूलत्वं तत्रैव विभक्त्यर्थैकदेशे यस्माकं विभक्त्यर्थः वर्तते प्रकृतवाक्यार्थविषयकबोधफलकसूत्राभिमुखी भावरूप व्यापार ज्ञानानुकूल व्यापारः तत्र एकदेशे सूत्रनिष्ठ अभिमुखी भावरूप व्यापारे तत्र वृत्तित्व संबंधेन रामादेः
आधेयता संबंधेन प्रकृत्यतरामादेर एव अन्वयः तथा च इच्छायाः तत्र वैशिष्ट्यं विषयत्व संबंधेन धात्वरक्षणादौ अन्वया इति अस्माकं वदन्ति। अतएव लिखन्ति संबोधन पदं च यच्च तत् क्रियायां विशेषणम्। एवं रीत्या मतमतान्तरेण नानाविधाः पक्षास्माकं शास्त्रेषु भवन्तः निरूपिताः भवन्ति इति पश्यन्तु। तत्र किं किं कर्तव्यम्? संबोधन विषये वृद्धानां प्राचीनानां वैयाकरणानां संबोधन पदार्थः न वाक्यार्थः। एवं नव्यानां लिखितमस्य क्रियासु विनियुज्यते। अनेन क्रियान्वितत्वम् एव बोधयति। तथा च प्रत्यार्थद्वारा संबोधनस्य क्रियायाम् अन्वयः भवति इति अस्माकम् एते आचार्याः वदन्ति। तथा च संबोधनस्थले उद्देश्यविधेयभावः वाक्यार्थः भाति। अस्माकम् आचार्याणाम् इयं युक्तिः। तथा च अत्र मतभेदेन तार्किकाणां कश्चन खलु पक्षः भिन्नः, शाब्दिकानां मतेपि द्वौ पक्षौ भवतः। ते वाक्पदी ग्रन्थतः उभौ विपक्षौ समागतौ। एवञ्च नैयायिकानामपि मते भिन्न भिन्न पक्षः समायाति। तथा च भाट्टचिन्तामणि रीत्या श्री गाघाभट्ट आचार्यमतेनापि अस्माकं संबोधन तत्र विभक्तिया भवति संबोधने सा अनुवादिका न तु बोधिका इति तर्कपाद चिंतामणि ग्रंथः तर्कपाद ग्रंथः सः ग्रंथः इदानीमेव मया अत्र भणितः प्रतिपादितः। तत्रापि बहूनां पक्षाणां तत्र तत्र उल्लेखः आचार्येण कृतः वर्तते। एवं सर्वत्रापि प्रायः तत्र तत्र संबोधन विभक्ति निरूपण प्रसंगे ते पक्षाः समायान्ति। अतः सर्वत्रैव अस्माकं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा अनेन संबोधनस्य आधिक्यात् प्रातिपदिकार्थत्वेन नास्तिकतार्थता इति एकः पक्षः। तत्र यथा भाट्टचिन्तामणि ग्रन्थरीत्या ते तु कथयन्ति संबोधने च अनेन सूत्रेण या प्रथमा नियम्यते प्रतिपाद्यते तस्य संबोध्यत्वेन शक्ति वर्तते। अपि तु इदं सूत्रं किं करोति तदानीं तद् केवलम् आमन्त्रितसंज्ञायाः याम् एतस्य उपयुक्तता आमन्त्रितसंज्ञाद्वारा एव अस्य सूत्रस्य चरितार्थता
एवं च संबोधने या प्रथमा सा आमंत्रितम् सूत्रार्थः आचार्येण कृतः वर्तते इति कृत्वा अतः अतो न प्रथमायाः किंचित् वाच्यं किंतु आख्यात युक्तार्थानुवाद इति दिक् इति तर्कपाद ग्रंथः इति मतमतांतरम् आदाय संबोधने च इदं यदस्माकं कारक प्रकरणे वर्तते सूत्रं तच्च सूत्रम् अत्यंतं विभिन्न मतांतरेण विशिष्टं वर्तते। ते पक्षाः तत्र तत्र शास्त्रेषु निरूपिताः। इतोपि अधिकाः विचाराः संबोधने चेत् सूत्रविषये तस्मिन् तस्मिन् ग्रन्थे ते विचाराः विलक्षणाः विचाराः उपलभ्यन्ते। तत्र तत्र ते ग्रन्थाः अवश्यमेव अस्माभिः आलोकनीयाः चिन्तनीयाः। येन अस्माकं शास्त्राणां संरक्षणद्वारा संबोधने चेत् सूत्रस्य सम्यक्तया ज्ञानं भवेत्। अतः संबोधने च इति सूत्रस्य विविधमतमतान्तररीत्या यद्व्याख्यानम् अत्रैव समाप्यते।